या रक्ताम्बुजवासिनी विलसिनी चंडासु तेजस्विनी, या रक्ता रुद्रांबरा हरि सखी या श्री मनोलहादिनी, या रत्नाकर मंथनाथ प्रंगटिता विष्णुतया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी विलसिनी चंडासु तेजस्विनी, या रक्ता रुद्रांबरा हरि सखी या श्री मनोलहादिनी, या रत्नाकर मंथनाथ प्रंगटिता विष्णुतया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी विलसिनी चंडासु तेजस्विनी, या रक्ता रुद्रांबरा हरि सखी या श्री मनोलहादिनी, या रत्नाकर मंथनाथ प्रंगटिता विष्णुतया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी विलसिनी चंडासु तेजस्विनी, या रक्ता रुद्रांबरा हरि सखी या श्री मनोलहादिनी, या रत्नाकर मंथनाथ प्रंगटिता विष्णुतया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी विलसिनी चंडासु तेजस्विनी, या रक्ता रुद्रांबरा हरि सखी या श्री मनोलहादिनी, या रत्नाकर मंथनाथ प्रंगटिता विष्णुतया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी विलसिनी चंडासु तेजस्विनी, या रक्ता रुद्रांबरा हरि सखी या श्री मनोलहादिनी, या रत्नाकर मंथनाथ प्रंगटिता विष्णुतया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी विलसिनी चंडासु तेजस्विनी, या रक्ता रुद्रांबरा हरि सखी या श्री मनोलहादिनी, या रत्नाकर मंथनाथ प्रंगटिता विष्णुतया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी विलसिनी चंडासु तेजस्विनी, या रक्ता रुद्रांबरा हरि सखी या श्री मनोलहादिनी, या रत्नाकर मंथनाथ प्रंगटिता विष्णुतया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी विलसिनी चंडासु तेजस्विनी, या रक्ता रुद्रांबरा हरि सखी या श्री मनोलहादिनी, या रत्नाकर मंथनाथ प्रंगटिता विष्णुतया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी विलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा। हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णू सगळ्या गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा। हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णू सगळ्या गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा। हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णू सगळ्या गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा। हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णू सगळ्या गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा। हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णू सगळ्या गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा। हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णू सगळ्या गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा। हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णू सगळ्या गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा। हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णू सगळ्या गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा। हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णू सगळ्या गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा। हरिसखी। या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णु तनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णु तनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णु तनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णु तनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णु तनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णु तनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णु तनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णु तनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णु तनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर। मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा। भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी, या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरि सखी या श्री मनोल्हादिनी। या रत्नाकर मंथनाथ प्रंगटिता विष्णु सवया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरि सखी या श्री मनोल्हादिनी। या रत्नाकर मंथनाथ प्रंगटिता विष्णु सवया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरि सखी या श्री मनोल्हादिनी। या रत्नाकर मंथनाथ प्रंगटिता विष्णु सवया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरि सखी या श्री मनोल्हादिनी। या रत्नाकर मंथनाथ प्रंगटिता विष्णु सवया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरि सखी या श्री मनोल्हादिनी। या रत्नाकर मंथनाथ प्रंगटिता विष्णु सवया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरि सखी या श्री मनोल्हादिनी। या रत्नाकर मंथनाथ प्रंगटिता विष्णु सवया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरि सखी या श्री मनोल्हादिनी। या रत्नाकर मंथनाथ प्रंगटिता विष्णु सवया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरि सखी या श्री मनोल्हादिनी। या रत्नाकर मंथनाथ प्रंगटिता विष्णु सवया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरि सखी या श्री मनोल्हादिनी। या रत्नाकर मंथनाथ प्रंगटिता विष्णु सवया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी। या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा। रामा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुसवया गेहिनी श्यामा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुसवया गेहिनी श्यामा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुसवया गेहिनी श्यामा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुसवया गेहिनी श्यामा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुसवया गेहिनी श्यामा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुसवया गेहिनी श्यामा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुसवया गेहिनी श्यामा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुसवया गेहिनी श्यामा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुसवया गेहिनी श्यामा पातु मनोरमा। भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चण्डासु तेजस्विनी, या रक्ता रुधिराम्बरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात् प्रकटिता विष्णुसवया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चण्डासु तेजस्विनी, या रक्ता रुधिराम्बरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात् प्रकटिता विष्णुसवया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चण्डासु तेजस्विनी, या रक्ता रुधिराम्बरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात् प्रकटिता विष्णुसवया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चण्डासु तेजस्विनी, या रक्ता रुधिराम्बरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात् प्रकटिता विष्णुसवया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चण्डासु तेजस्विनी, या रक्ता रुधिराम्बरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात् प्रकटिता विष्णुसवया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चण्डासु तेजस्विनी, या रक्ता रुधिराम्बरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात् प्रकटिता विष्णुसवया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चण्डासु तेजस्विनी, या रक्ता रुधिराम्बरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात् प्रकटिता विष्णुसवया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चण्डासु तेजस्विनी, या रक्ता रुधिराम्बरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात् प्रकटिता विष्णुसवया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्ताम्बुजवासिनी बिलसिनी चण्डासु तेजस्विनी, या रक्ता रुधिराम्बरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात् प्रकटिता विष्णुसवया गेहिनी, सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती। या रक्तांबुजवासिनी बिलसिनी चंडासु तेजस्विनी। या रक्ता रुधिरांबरा हरिसखी या श्री मनोल्हादिनी। या रत्नाकर मंथनात प्रंगटिता विष्णुतनया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मीश्च पद्मावती।